ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम् इति मंगलश्लोकः। नमस्ते नमस्ते सर। गतपाठे अस्माभिः किं किं दृष्टं? गतपाठे प्रकृतिभावसन्धिमधिकृत्य पाठः आसीत्। तत्र प्लुतः नाम कः इति आदौ दृष्टं। तदनन्तरं प्लुतः कदा भवति इति आदौ दृष्टं। कदा भवति? दूरात् धूते च वाक्यस्य टेः प्लुत उदात्तः। दूरात् संबोधने यद्वाक्यं तस्य वाक्यस्य टिभागस्य प्लुतः भवति, नाम अज्वर्णस्य अन्तिम अज्वर्णस्य प्लुतः भवति, स च उदात्तः इति। तदनन्तरं प्रगृह्यो नाम कः इति दृष्टं। कः प्रगृह्यः भवति? ईदूदे द्विवचनं ऊकारान्तम् एकारान्तं च यत् द्विवचनं भवति रूपं, द्विवचनस्य अन्ते यद् ईकारः ऊकारः एकारः च भवति, सः वर्णः प्रगृह्यसंज्ञकः भवति इति दृष्टम्। तदनन्तरम् अपरं सूत्रं किं दृष्टं? प्रगृह्यसंज्ञाविधायकं सूत्रम् अदसोमात् इति। अतः शब्दावयवः यः मकारः तस्मात् परत्र ईकारः एवं ऊकारः अस्ति चेत् एतौ द्वौ वर्णौ प्रगृह्यसंज्ञौ भवतः इति। प्लुतः इति ज्ञातः, प्रगृह्यः इति ज्ञातः। अधुना प्रकृतिभावविधायकं सूत्रं किं भवति? प्लुत प्रगृह्या अचि नित्यं प्लुताः प्रगृह्याश्च अचि परे नित्यं प्रकृत्या भवन्ति, नित्यं स्वभावतः भवन्ति, यथा सन्ति तथैव भवन्ति इति दृष्टम्। तदनन्तरं प्रगृह्यसंज्ञाविधायकानि सूत्राणि अन्येपि सन्ति। तत्र मध्ये किं दृष्टं? चादयो सत्वे निपात इति संज्ञाविधायकसूत्रं। निपात इति केषां नाम भवति इति आदौ दृष्टम्। चादयः असत्वे, चादि गणे ये शब्दाः पठिताः, नाम यानि शब्दस्वरूपाणि पठितानि तेषां निपातः इति संज्ञा भवति। कदा? संख्या कारक सहिततया उपयोगः भवति चेत्, नाम लिङ्गसंख्याकारकान्वयित्वं सत्वं तदभावः असत्वं। यत्र लिङ्गं संख्या कारकं नाम विभक्तिः न भवति तद् असत्वं। तदेव अन्यया रीत्या पठितवन्तः। किं? क्रिया अन्वयित्वं सत्वं नाम क्रियाजनकत्वं। क्रियायां कथञ्चित् अन्वयं प्राप्य क्रियाम् उत्पादयन्ति, क्रियां जनयन्ति ये, ते सर्वे सत्वपदार्थाः भवन्ति। तद् अभावः यत्र अस्ति, नाम ये तथा न कुर्वन्ति ते असत्वाः। अस्तु, तर्हि असत्ववाचकाः असत्वार्थे विद्यमानाः चादयः निपातसंज्ञकाः भवन्ति इति ज्ञातम्। अनन्तरं प्रादयश्च, प्रादयः अपि तथैव असत्वार्थे विद्यमानाः प्रादयः अपि निपातसंज्ञकाः भवन्ति इति दृष्टम्। एतावत्। अद्य अग्रे निपातसंज्ञा इति ज्ञातं खलु? तत् निपातसंज्ञा किमर्थं? यस्य निपात इति संज्ञा भवति तत्र कस्यचित् प्रगृह्यसंज्ञा अपि भवति, अतः निपातसंज्ञा किम् इति ज्ञातम्। अधुना निपातः यः एकाज्रूपः निपातः, निपाताः बहवः सन्ति। तत्र च, तत्र एक एव अच् अस्ति, अवन् वा च आ, तादृश एकाच् रूपः निपातः, एकाज् यत्र निपाते अस्ति सः प्रगृह्यसंज्ञा भवति। तद्बोधनार्थं सूत्रम् आरभते। निपात एका जनाङ्, निपातः एकाच्
अनांग इति पदच्छेदः। निपातः एकाच अनांग। यः निपातः एकाच भवति, नाम एक एव अच् अस्ति यस्मिन् निपाते, यस्य निपातस्य एक एव अच्, तस्य अन्ये वर्णाः न सन्ति, तादृशः निपातः प्रगृह्यसंज्ञा भवति तस्य। तर्हि प्रादिगणे आङ् इति एकः निपातः अस्ति खलु, प्रा परा अप सम् अनु अव निस् निर् तुस् दुर् वि आङ् इति। यद्वयं गच्छति आगच्छति इति प्रयुञ्जमहे, नयति आनयति इति, सः आङ् अपि एकाचेव। नकारं निष्कासयामश्चेत् इत्संज्ञकवर्णं निष्कासयामश्चेत् एकाचेव, परन्तु आङ् इत्यस्य तावत् प्रगृह्यसंज्ञा नास्ति, अनाङ् न आङ्। आङ् इत्यस्य तावत् प्रगृह्यसंज्ञा नास्ति। आङ् त्यक्त्वा अन्ये ये एकाज्निपाताः सन्ति, प्रादिगणे चादिगणे च एकाज्निपाताः ये सन्ति, तस्य प्रगृह्यः इति संज्ञा भवति। प्रगृह्यसंज्ञा किमर्थं? प्रगृह्यात् परत्र यदि अज्वर्णः अस्ति चेत् सन्धिः न भवति, यथा अस्ति तथैव तिष्ठति। So today we are starting with this sutra, Nipata Ekajanang. This sutra tells about the Nipatas. Yesterday in last class we learnt about what are Nipatas, the Pradis and Chadi, the letters, which are the words which are in Pradigana and Chadigana, and which are in the meaning of Asatvam. Asatvam, those are called Nipatas. And out of these Nipatas, which have only one letter, one vowel, which Nipatas are only of one letter, one vowel letter, those Nipatas are called Pragrihyam. And we shouldn't consider Ang. Even though Ang has only one Akara, if we remove that Itsamyang Akara, then it also only Akara, only one vowel, Nipata. But excluding Ang, all other Nipatas which are only one vowel letters, they are considered as Pragrihya letters or Pragrihyam. There are three words in this sutram. Nipataha ekach anang. Nipataha yaha bhavati सः कीदृशः? एकाच. एकाच नाम एकश्चासौ अच् च, एक एव अच्, अच्चं त्यक्त्वा अन्ये वर्णाः यत्र न सन्ति। मम हल् अच् एवमपि न भवेत्, केवलम् एक एव अच् यत्र अस्ति, एकाच् रूपः निपातः। तादृश निपातः आङ् त्यक्त्वा, आङ् इति शब्दस्वरूपं त्यक्त्वा ये निपाताः सन्ति तेषां प्रगृह्यम् इति संज्ञा भवति। एकाच्यो निपातः आङ् वर्जः, आङ् विना, आङ्गं विना सः प्रगृह्य संज्ञकः भवति। प्रगृह्य संज्ञा भवति चेत् अचि परे तस्य सन्धिः न भवति, सन्धिकार्यं न भवति। If we consider any pragrihyam letter, any vowel which is pragrihyam, then that pragrihyam letter, if any ach also following that pragrihyam letter, then it will be remain same as it is. There won't be any sandhikaryam. Let's see some examples. I iti nipatah asti, chadi gane asti, I iti nipatah. तस्य कः अर्थः? विस्मयः। इ इति चेत् ओ इति विस्मयः। तर्हि इ इन्द्रः इति प्रयोगः अस्ति। तर्हि इ इति निपातः ओ इन्द्रः वा इत्यर्थे इदं प्रयुक्तम्, इ इन्द्रः इति। तर्हि तत्र इ इति एकाच निपातः, अतः तस्य प्रगृह्य संज्ञा अस्ति अनेन सूत्रेण, निपात एका जना इति सूत्रेण प्रगृह्य संज्ञा अस्ति इति कृत्वा तत्र परत्र अज् अस्ति चेदपि तत्र सन्धिकार्यं न प्रवर्तते, इ इन्द्रः इत्येव भवति। उ इति वितर्के, वितर्को नाम वादः,
आर्ग्युमेंट उ इति निपातस्य अर्थः वितर्कः तर्हि उ उमेशः इति तत्रापि उ इत्यपि निपातः एकाज् निपातः अतः तस्य प्रगृह्य इति संज्ञा भवति यतः प्रगृह्यम् इति उच्यते तदनन्तरम् अच् अस्ति चेदपि तत्र सन्धिकार्यं न भवति यथा अस्ति तथैव भवति उ उमेशः इति तर्हि आङ् वर्ज्यम् इति उक्तं खलु आङ् तत्तु त्यक्तव्यं तदस्ति चेदपि सन्धिः भवति इत्येव अर्थः खलु तस्य प्रगृह्यसंज्ञा न भवति तर्हि सन्धिः भवति तर्हि आङ् द्विविधमस्ति एकः ङित् दकार इत्संज्ञकः अपरः केवलः आकारः कथं जानीमः वयं सर्वत्र प्रयोगे इत्संज्ञां विनिर्मुक्त निर्मुक्त्यैव प्रयोगं कुर्मः इत्संज्ञां निष्कास्यैव प्रयोगं कुर्मः तर्हि इत्संज्ञां निष्कासयामश्चेत् सर्वत्र आ इत्येव भवति तर्हि अयम् आकारः आङ् वा नो चेत् अनाङ् वा न चेत् केवल आकार इत्संज्ञा नास्ति वा इति कथं जानीमः इति चेत् तत्र यस्य आकारस्य इत्संज्ञा भवति स एव निषिध्यते अत्र तस्यैव प्रगृह्यसंज्ञा न भवति अन्यः यः आकारः अस्ति स एकाच् निपातः तस्य तु प्रगृह्यसंज्ञा भवति एवं सन्धिः न भवति तर्हि अधुना प्रश्नः कथं जानीमः कः निपातः आङ् कः निपातः केवलम् आ इति कथं जानीमः इत्येतत् अत्र वदति वाक्यस्मरणयोः अङ्गित् यः आकारः वाक्यस्मरणयोः वाक्ये अर्थे एवं स्मरणार्थे च प्रयुक्तः सः अङ्गित् नाम गित् नास्ति सः न ङित् अङ्गित् अन्यत्र एतद् भिन्नार्थे यत्र अस्ति आकारः सः ङित् उदाहरणं दृष्ट्वा ज्ञातुं शक्नुमः पश्यन्तु आ एवं नु मन्यसे आ एवं नु मन्यसे एवं भवान् चिन्तयति वा एवं भवान् मनुते वा इति पृच्छति तर्हि वाक्यं वाक्यप्रयोगे अधुना एवं भवान् मन्यते वा भवान् एवं चिन्तयति वा इत्यर्थे तत् द्योतनार्थं आ एवं भवान् नाम ओ तदेव तत् एक्सप्रेशन कथम उच्यते ओ ऐसे सोच रहे हो क्या वो ऐसे उसी अर्थ में वो ओ भी हम बोलते हैं वो ओ का और अलग से कुछ अर्थ नहीं होता है आ एवं नु मन्यसे इति तर्हि वाक्यार्थे एव सः आ प्रयुक्तः अतः अत्र नकारः नास्ति अनन्तरम् आ एवं किल तत् आ एवं किल तत् एवं खलु तत्र उक्तम् इति स्मरणार्थे तर्हि स्मरणार्थे यः आकारः सः अङ्गित् नाम ङित् नास्ति तत्र ङकार इत्संज्ञकः नास्ति ङकार इत्संज्ञकः नास्ति चेत् प्रगृह्यसंज्ञा अस्ति प्रगृह्यसंज्ञा अस्ति चेत् सन्धिः न भवति अवगतं वा परन्तु एतद् अर्थद्वयं त्यक्त्वा अन्यत्र कुत्रचित् आ अस्ति चेत् तत्र ङित् एव सः आकारः ङित् अस्ति इति कृत्वा तत्र प्रगृह्यसंज्ञा न भवति प्रगृह्यसंज्ञा न भवति किमर्थं निपात एकाच् अनाङ् इति उक्तमस्ति न आङ् इति आङ् इत्यस्य प्रगृह्यसंज्ञा नास्ति अतः तत्र सन्धिकार्यं भवति ईषद् इत्यर्थे आङ् इति निपातस्य प्रयोगः भवति ईषत् लिटिल बिट इत्यर्थे ईषत् उष्णम् इट्स लिटिल बिट वार्म ल्यूक वार्म तस्मिन् अर्थे आ उष्णम् आङ् उष्णं ङकार इत्संज्ञकः गच्छति आ उष्णम् अत्र सन्धिकार्यं भवति ओष्णम् कः सन्धिः गुणः सन्धिः सूत्रम् अदेङ् गुणः आद् गुणः आद् गुणः अदेङ् गुणः गुण संज्ञा विधायकं सूत्रम् स गुण संधि विधायकं सूत्रम् आद् गुणः so let's see these examples there is a nipata e which means vismaya or
what we say, Ascharyam, Ashcharyarthe. So, Indraha, this ikara is ekaj nipataha. This is a nipata and it has only one vowel ikara. So, it can be considered as pragrihyam, and this pragrihyam letter ikara, nipata, whenever followed by any ach, then it will remain same as it is. Indraha, like that. U, another nipata, U, which means argument, or in the meaning of argument, vitarke, U vitarke. So, U umeshaha. So here also, U is nipata, ekaj nipataha. So that's why it can be considered as pragrihyam, and pragrihyam letter, whenever pragrihyam letter is followed by any ach, then there won't be any sandhi, it will remain same. And now, one more thing. And the sutra says that one vowel nipata it can be considered as pragrihyam. But we should not consider ang. But there are two nipatas are there, ang and a. One has itsamya letter nakara, and one akara, it doesn't have any itsamya letter. But whenever we use any shabda swarupam, then we don't use that itsamya letters. So after removing this itsamya letter nakara, that also we find that rupam also a, and another letter nipata which is akara, that also same with this ang after removing that itsamya. So how to identify which is ang and which is a? Because as per the sutram, only ang we should not consider as pragrihyam. So the akara which has its samya letter nakara has its samya letter, that akara we should not consider as pragrihyam. We should not consider as pragrihyam. But another akara which doesn't have the its samya letter nakara, which is the plain akara, that can be considered as pragrihyam. And when that is pragrihyam, then if any vowel follows that akara, pragrihya akara, then no sandhi will be happen. So now the question is how to identify which is ang and which is a. Here there is a vartikam, vakya smaranayoho angit. Whenever we use that akara in these kind of expressions, then that is simple akara without its nakara itsamya letter. A evam numanyase. Oh, you are thinking like this? In that expression, when we use that akara, then this is not ang, only plain akara nipata. And smaranarthe, whenever we use this akara expression in the meaning of remembering something, a evam kila tat, oh, this is, yes, I am remembering, he told like this. So here that starting expression which we gave o, in that place we are using a. So this is also in the same meaning, remembering something. So in these two cases, the a which we see or which we listen, that is plain akara without any samya letter. So this plain akara can be considered as pragrihyam. And whenever it is pragrihyam, the following, if any ach is following this akara, that will remain same. That's why in these two examples, a evam nu manyase, there is no sandhi. Otherwise, there is a chance of vruddhi sandhi. A evam kila tat. But apart from these two meanings or these two expressions, whenever we see a, that we should consider as ang. It means
it has nakara its samya. So whenever ang is there, it can't be considered as pragrahyam. So if it is not pragrahyam, then the whichever sandhi has to be happen, we should do that sandhi. Ang ushnam. Here ang means little bit. Ushnam is warm. So a ushnam. There will be there is a chance to make guna sandhi. So we should use oshnam. Moving to next sutra. Ot, another sutram which tells about another pragrahyam. Ot, odantaha nipataha api pragrihya samyakah bhavati. Ot nama taparakaranam kritamasti. Dirgha okara. Dirgha okarantaha nipataha yaha bhavati. Chadigane asti. So अपि प्रगृह्य सम्यकः भवति. कः सः निपातः? अहो इति. अत्र आहे इति अस्ति, तद् परिवर्तनीयम्. अहो इति. अहो अहो ईशाः आश्चर्यार्थे. अयमपि निपातः आश्चर्यार्थे. अहो ईशाः. तर्हि अहो इति निपातः ओकारान्तः निपातः. एकाज् निपातश्चेदपि प्रगृह्यं भवति. ओकारान्त निपातश्चेदपि प्रगृह्यं भवति. अतः अहो ईशाः. अहो इति आश्चर्यार्थे. ओकारः एवं परत्र अच्वर्णः अस्ति. कः सन्धिः भवेत्? पिन ड्रॉप साइलेंट. कः सन्धिः भवेत् वदन्तु? एचो यवायावः अयवायाव सन्धिः. एज् वर्णः अस्ति खलु. ओकारः एज् वर्णः, परत्र अज्वर्णः अस्ति. अतः अहवीशाः इति किमपि भवेत्. तत्र पुनः वकारस्य विकल्पेन लोपः. केन सूत्रेण? लोपशाकल्यस्य इति सूत्रेण. तर्हि अह ईशाः इति तत्र पुनः सन्धिः भवति वा? न भवति. किमर्थं? पूर्वत्रा सिद्धम् इति. एतत् सर्वं स्मर्तव्यम्. अस्तु. तर्हि ओकारान्तः निपातः यः अस्ति तस्यापि प्रगृह्यं. नाम तस्य इत्युक्ते तस्य ओकारस्य प्रगृह्यम् इति संज्ञा भवति. यदा ओकारस्य प्रगृह्यम् इति संज्ञा भवति, परत्र अच् अस्ति चेदपि सन्धिः न भवति. यथा अस्ति तथैव तिष्ठति. Here it is another sutra which tells about another pragrhyam out of those nipatas which has okara at this at its end, or a nipata which ends with okara, dirgha okara. That okara also can be considered as pragrhyam. And whenever it is considered as pragrhyam, if any raj letter or vowel is following that okaranta nipata, it will be remain same without any sandhikaryam. For example, aho ishaah. Aho is आश्चर्यार्थकं निपातम् अव्ययम्. So aho ishaah, it will remain same. There won't be any sandhi. Otherwise, there will be chance of there is a chance of ayavayava sandhi, avadeshah, ahav ishaah, ahavishaah, and an optional lopa using lopa shakalyasya. So vakara will be omitted optionally, aha ishaah, and further there won't be any guna sandhi because of the sutram purvatra siddham. You can remember previous classes. Yes. Sir, if you go to the previous slide, I had one question. So only E and U are here, or is also going to be there? Yes, yes. Also we took that in example. Evam nu manyase. Here is pragrhyam. Evam kila tat. Also there. And some other vowels also there, which are one vowel nipatas, and those nipatas can be considered as pragrhyam. Okay, sir. Can you give me an example of, let's say, like how the change would happen?
change won't happen. Change won't happen. Sorry, change won't happen. Yeah. Yeah, it's there. A evam nu manyase. Here a is nipata and ekara is following akara, even though there won't be sandhi. Otherwise, there would be vriddhi sandhi. Okay. Okay. Sir, in oath, how do we know it's only dirgha and not pluta? Because that is taparakaranam okara. If it is pluta, then there will be a 3 symbol after okara. Oh. And can we have a practice sheet for this sandhis we are learning so we know? Yes, sure. I'll provide this practice sheet in this platform itself. From there, you can download and do practice. सर ये जो तीसरा है अहे इशाहा इसमें अहे आहे नहीं सर, आहो वो टाइपो एरर है वो। हाँ बस यही कह रहा था जी जी। अहो ईशाह। Now moving to next sutra. Sambuddhau शाकल्यस्येतावनार्षे संबुद्धौ शाकल्यस्य इतौ अनार्षे इति 4 पदानि सन्ति अस्मिन् सूत्रे। इदमपि प्रगृह्य संज्ञा विधायकं सूत्रम्। अन्यस्य कस्यचित् प्रगृह्य संज्ञा विधायकं सूत्रम्। संबुद्धौ शाकल्यस्य इतौ अनार्षे। संबुद्धौ, संबुद्धि नाम कः? संबुद्धिः इति संबोधने यत् रूपं प्रयुज्यते खलु, रामः इति शब्दस्य हे राम, हरिः इति शब्दस्य हे हरे, गुरुः इति शब्दस्य हे गुरो, धाता इति शब्दस्य हे धातः, पिता इति शब्दस्य हे पितः, रमा इति शब्दस्य हे रमे। एवं रूपेण संबोधन रूपाणि सन्ति खलु, तदेव संबुद्धिः इति उच्यते। संबुद्धिः इति संबुद्धौ नाम संबुद्धि प्रत्ययः। अधुना रामः इति चेत् किं भवति? राम एवं सु इति प्रत्ययः भवति। उभयोः मेलने रामः इति रूपं भवति। तद्वत् संबुद्धौ अपि हे रामे हे राम इत्यत्रापि राम तत्रापि सु इत्येव प्रत्ययः, परन्तु अयं संबुद्धि प्रत्ययः। तस्य लोपः भवति, राम इत्येव तिष्ठति, हे राम। अवगतं वा? तर्हि संबुद्धि इत्युक्ते वस्तुतः प्रत्ययस्य नाम। संबोधने यः सुप्रत्ययः अस्ति तस्य नाम संबुद्धिः इति। तद्वशात् संबोधन रूपमपि संबुद्धिः इति उच्यते। तर्हि संबुद्धौ नाम संबुद्धि प्रत्यये परे। संबुद्धि प्रत्ययः यः अस्ति तस्मिन् संबुद्धि प्रत्यये परे नाम प्रत्यये परे नास्ति, संबुद्धि निमित्तके, संबुद्धि प्रत्ययं निमित्तीकृत्य इति। निमित्तीकृत्य नाम संबुद्धि प्रत्यय को निमित्त की तरह बनाकर, नाम संबुद्धि प्रत्यय की वजह से यह ओकारः भवति। अत्र अनुवृत्तिः किं किम् आगच्छति? प्रगृह्यम् इति अनुवृत्तिः। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रात् प्रगृह्यम् इति अनुवर्तते। ओत् इति पूर्वसूत्रमपि अनुवर्तते। ओत् इति ओकारः इति। तर्हि संबुद्धौ यः ओत् इत्यर्थः, नाम संबुद्धिं निमित्तीकृत्य यत्र ओकारः प्रवर्तते तस्य अर्थः कः इति अग्रे वदामि। शाकल्यस्य नाम शाकल्य महर्षेः मते। अनेन किं ज्ञायते? विकल्पतया भवति। अन्यस्य महर्षेः मते इति चेत् तद् वैकल्पिकम्। शाकल्यस्य मते इतौ एतादृश ओकारः यत्र भवति तदनन्तरं यदि इति इति शब्दः अस्ति चेत्, इतौ नाम इति इति यथा हरिशब्दस्य सप्तमी एकवचनं हरौ इति भवति, तद्वत् इति इति शब्दस्य सप्तमी एकवचनं इतौ। वस्तुतः इति शब्दस्य विभक्तयः भवन्ति वा?
इति इति इतयः इति रूपाणि भवन्ति वा? न भवन्ति। परन्तु पाणिनिः महर्षिः किं करोति, इति शब्दस्य अनुकरणं कृत्वा, अनुकरणं नाम इमिटेशन् कृत्वा तस्य विभक्तिं योजयति। नो चेत् इति शब्दे परे इति एतावत् बृहत् लेखनीयं भवति। तस्य स्थाने इतौ इति एतावदेव लिख्यते चेत् अलं भवति। इतौ नाम इति शब्दे परे इति शब्दः परत्र अस्ति चेत् इति एतावत् लेखनीयं भवति। तस्य स्थाने इतौ इति प्रयोगः क्रियते। कीदृशः इतौ? अनार्षे इतौ। अनार्षे नाम कः अर्थः? न आर्षः अनार्षः, न आर्षः अनार्षः, तस्मिन् अनार्षे। आर्ष शब्दस्य कः अर्थः? लिखित्वा स्थापयन्तु। आर्षः नाम वेदः। वेदः, आर्षः नाम वेदः। एवं अन्योपि अर्थः अस्ति। आर्षः नाम ऋषिणा प्रोक्तं, यत्किमपि ऋषिणा उक्तं तद् आर्षम् इति उच्यते। नाम रामायणं, महाभारतम् एवं पुराणानि, स्मृतिग्रन्थाः एते सर्वे आर्षग्रन्थाः इति उच्यन्ते। अधुना अष्टाध्यायी अपि आर्षं पाणिनिमहर्षिणा कृतं, वार्तिकानि अपि आर्षं, महाभाष्यमपि आर्षं, ऋषिणा यद्यत् कृतं तत् आर्षम्। एवं आर्ष शब्दस्य वेदे अपि प्रयोगः अस्ति, परन्तु वेदस्तावत् केनापि न कृतं। वेदः केनापि न कृतं, तत् नित्यं। वेदशब्द वेदः इत्यर्थेपि आर्ष शब्दस्य प्रयोगः अस्ति। अत्र आर्ष शब्दस्य वेदः इत्यर्थः। आर्ष शब्दस्य ऋषिणा प्रोक्तं नाम उक्तम् इत्यर्थेपि आर्ष शब्दस्य प्रयोगः अस्ति। आर्षः नाम वेदः एवं ऋषिणा प्रोक्तम् इति अर्थद्वयं भवति। अत्र तु वेदः इत्यर्थः। तर्हि अनार्षं वेदः नाम वैदिकः। वेदे यः इति शब्दः सः आर्षः इति शब्दः। वेद भिन्ने लौकिके यः इति शब्दः अस्ति सः अनार्षः इति शब्दः। तर्हि अनार्ष इति शब्दः नाम लौकिक इति शब्दः इति अर्थः। अनार्षः इति शब्दः नाम लौकिक इति शब्दः। तर्हि संबुद्धि प्रत्ययं निमित्तीकृत्य यत्र नाम संबुद्धौ यत्र ओकारः भवति इत्यर्थः। संबुद्धि रूपे यत्र ओकारः भवति सः ओकारः प्रगृह्यः भवति। कदा? लौकिक इति शब्दः यत्र परत्र अस्ति चेत् प्रगृह्यः भवति। तदपि कथं? विकल्पेन। शाकल्यस्य मते अतः विकल्पेन प्रगृह्यं भवति। पाणिनि मते प्रगृह्यं नास्ति, सन्धिकार्यं भवति। अधुना पश्यामः। विष्णो इति कश्चन वाक्यप्रयोगं करोति, विष्णो इति। तर्हि तत्र विकल्पेन प्रगृह्य संज्ञा भवति। संज्ञा भवति चेत् तथैव तिष्ठति, विष्णो इति। प्रगृह्य संज्ञा नास्ति चेत् किं भवति? एचो यवा यावः इति सूत्रेण अवादेशः भवति। विष्णव इति तस्य पुनः लोपशाकल्यस्य इति सूत्रेण विकल्पेन वकारलोपः भवति। वकारलोपे कृते विष्ण इति। तदनन्तरं संधि गुणसन्धिः न भवति, विष्णेति इति न भवति। किमर्थं? पूर्वत्र सिद्धम् इति सूत्रेण लोपशाकल्यस्य इति सूत्रम् असिद्धं भवति। एवं त्रीणि रूपाणि भवन्ति। विष्णो इति, विष्ण इति, विष्णव इति, विष्ण इति। सन्धिः भवति चेत् रूपद्वयं, सन्धिः नास्ति चेत् एकं रूपम्। नाम संबुद्धौ कुत्र ओकारः भवति? अनु विष्णु शब्दः उकारान्तः शब्दः, तस्य संबुद्धौ हे विष्णो इति भवति। गुरु शब्दः, तस्य संबुद्धौ हे गुरो। संबुद्धि निमित्त का ओकार, संबुद्धि की वजह से वहां ओकार आ गया है, संबुद्धि होने की वजह से। मतलब उकारांत शब्द, उकारांत स्त्रीलिंग शब्द, पुल्लिंग शब्द जो भी है। धेनु शब्द है, हे धेनो, ऐसे। So this sutra also tells about another pragahya samnya
संबुद्धौ शाकल्यस्येतावनार्षे संबुद्धौ शाकल्यस्य इतौ अनार्षे. There are four words in this sutra. Sambuddhau. Sambuddhi means the forms, noun forms which we use to call somebody. For Rama Shabda, Hey Rama is the Sambuddhi form. For Hari Shabda, Hey Hare is the Sambuddhi form. For Guru Shabda, Hey Guru is the Sambuddhi form. And for Vishnu Shabda, Hey Vishnu is the Sambuddhi form. So here, Sambuddhau means these Sambuddhi forms we should consider. And Shakalyasya. Shakalya is a previous Maharshi of earlier Vyakaranakara or Maharshi who has done Vyakarana before Panini Maharshi. So in Shakalyasa Maharshi's opinion, as per his opinion, Anarshe itau. Itau means iti shabde pare. Whenever iti, the word iti is following, and the iti also should be anarsham. Anarsham means no, na arshaha anarsha, which is not arsham. That is called anarsham. So what is arsham? The word arsham has two meanings. One is refers to Veda, and another is refers to the texts which are being said or done by Maharshis. So all the Puranas, Smriti Granthas, and history Granthas, Itihasa Granthas, Ramayanam, Mahabharata, all these texts can be named as Arsham. And Veda also called as Arsham. But Veda is not done by anyone, it is eternal. Okay, Nityam. So here, Arsham means Vedaha. So whenever the iti word is not related to Veda, or iti word is not found in Veda, Vedika, the iti is not a Vedic word. It means it's only the Laukika word, or it is normally used by us. Then that kind of iti shabda is called Anarsha iti shabda. If Avaidika iti shabda is following any okara, oath is the anuvritti. The previous sutra, oath, that sutra comes as anuvritti, and pragrhyam also comes as anuvritti. So in sambuddhi form, wherever the okara is there, and this okara, sambuddhi okara, is followed by avaidika iti shabda, then the okara will be considered as pragrhyam optionally. So whenever it is pragrhyam, then no sandhi will happen, but it is optional. So whenever it is not considered as pragrhyam, then echo yava yavaha, using this sutra, avadesha sandhi will happen. So Vishnav iti, and after avadesha, there is another karyam which is called vakara, omission of vakaraha, using lopa shakalyasya. So that's also again optional. So vakara, if vakara is omitting, then Vishna iti. If it is not omitting, then Vishnav iti. After finding Vishna iti form, there won't be further any sandhi because of purvatra siddham. Now moving to another sutra. Actually, this sutra is not related to this Prakriti Bhava, but indirectly it's related to Prakriti Bhava. Maya uyo vo va. Sutre chatvari padani santi. Mayaha, uyaha, vaha, va iti. Va iti chetu em janimaha vikalpaha iti. विकल्पः इत्यर्थे के शब्दाः प्रयुज्यन्ते? वा विभाषा अन्यतरस्याम्. एतत् पूर्वमेव उक्तं मया, लिखित्वा स्थापयन्तु इति. वा विभाषा अन्यतरस्याम् इति सूत्रे कुत्रचित् वा अस्ति चेत्, नो चेत् विभाषा इत्यस्ति चेत्, नो चेत् अन्यतरस्याम् इति पदमस्ति चेत्, तत्र विकल्पः अयं विधिः इति ज्ञायते.
अत्र सूत्रे वा इति अस्ति, अतः विकल्पः। वः इति प्रथमान्तं पदम्, वः नाम वकारः इत्यर्थः। वकारः आदेशत्वेन भवति। कस्य स्थाने? उयः इति षष्ठी, उय् इति निपातः। उय् इति शब्दस्य षष्ठी उयः इति। ञकारः इत्संज्ञकः सः गच्छति, उ इत्येव निपातः। तर्हि उ इति निपातः प्रगृह्य भवति वा न वा? एकाज् निपातः, निपात एकाजनाङ्, यः निपातः एकाज् निपातः सः प्रगृह्यः भवति। तर्हि उ इति वितर्के पूर्वं दृष्टं खलु, उ वितर्के उ उमेशः, स एव उय् इति निपातः। ञकारं त्यक्त्वा उ इति निपातः। मयः इति पञ्चम्यन्तं, मै इति प्रत्याहारः। के वर्णाः गृह्यन्ते मै इति प्रत्याहारे? ञमगाणानम् इत्यत्र मकारादारभ्य ञमगाणानं झफै खडधश् जबगडधश् खफ छठ थ चटतौ कपै यकारेण सह प्रत्याहारः। एते वर्णाः गृह्यन्ते। मै इति प्रत्याहारः, मयः इति पञ्चमी नाम मै प्रत्याहार वर्णात् परत्र इत्यर्थः। मयः परस्य उयः, उ इति निपातस्य, उय् इति निपातस्य ञकारः गच्छति, उ इति निपातस्य वकारः आदेशत्वेन प्रवर्तते विकल्पेन। कदा? आचि इति पदम् अनुवर्तते। नमो ह्रस्वादचि गमुन् नित्यम् इति सूत्रात् आचि इति पदम् अनुवर्तते। आचि परे मै प्रत्याहार वर्णः अस्ति अत्र, तदनन्तरम् उय् इति निपातः अस्ति, यत्र उ इत्येव भवति, ञकार इत्संज्ञकः। उ इत्यनन्तरं यदि अज् वर्णः अस्ति चेत् तदानीम् उ इति निपातस्य स्थाने वकारः विकल्पेन आदेशत्वेन प्रवर्तते। अवगतं वा? मयः परस्य उयः नाम उय् इति निपातस्य वकारः विकल्पेन आदेशो भवति। कदा? अचि परे, परत्र अज्वर्णः अस्ति चेत्। उदाहरणं पश्यामः। किम् उ उक्तम्, अत्र मध्ये यः उ इति अस्ति सः निपातः। किम् उ उक्तम्, तर्हि उ उक्तम् इत्यस्य सन्धिः न भवति। किमर्थं न भवति? उ इति निपातः एकाज् निपातः, अतः निपात एकाजनाङ् इति सूत्रेण तस्य प्रगृह्यसंज्ञा, प्रगृह्यसंज्ञा अस्ति इति सन्धिः न भवति। अतः किम् उ उक्तम् योजयित्वा पठामश्चेत् अधः अस्ति, पश्यन्तु, किमु उक्तम् इत्येव भवति। विकल्पेन उकारस्य वकारादेशः भवति इति उक्तं खलु, अतः किम् वु उक्तम्, किम् वुक्तम् इत्यपि विकल्पेन रूपं भवति। अवगतं वा? So maya uyovo va, this sutram has 4 letters. This is not directly related to prakriti bhava sandhi, but the u, earlier we have seen that example u vitarke, that ukara, actually that is ui nipata, nyakara is itsamnyaka letter, then after removing that itsamnya letter nyakara, only u will be there. So in sometimes that ukara will be replaced by vakara. So in what is that case? This sutra tells about mayaha, muyaha, vaha, va. There are 4 words. Mayaha, this is panchami vibhakti of mai. Prathama vibhakti is mai and panchami vibhakti of mai is mayaha. So what it defines that what is mai? Mai means it is a pratyahara starting from makara of nyamagananam sutram and ending with the yakara letter of kapai sutram. So these in between the letters which are between makara and yakara, those letters will be considered as mai pratyahara. Maya means after any mai pratyahara varna, if there is nipata u or ui, uyaha is षष्ठी vibhakti of ui. So u will be replaced with whatever in षष्ठी vibhakti, that is that we consider as
the replaceable letter. So U will be replaced by Vaha, means Vakaraha. Vaha is Prathama Vibhakti. So Vakaraha. And it is optional because the Va is there in Sutram. So that is optional. And when it will be replaced by Vakara, U will be replaced by Vakara, the Anuvritti comes from Achi. With the word Achi comes as Anuvritti from the Sutram. Gamo Hraswadachi Gamun Nityam. So whenever U Nipata is followed by Ach and following any Mai Pratyahara letter, then the U Nipata will be replaced by Vakaraha optionally. So here is the example. Kim U Uktam. Actually U is Nipata. Ekaj Nipata. So it is considered as Pragrhyam. So U Uktam will remain same as it is because of Prakriti Bhavaha. But here, before U Nipata, Makara is there, which is a Mai Pratyahara letter. Kim. So, though the U is followed by Ach, Uktam, Ukara, and following the Makara, which is Mai Pratyahara letter, that's why the U Nipata will be replaced by Vakaraha optionally. If it is replaced by Vakara, then the form will be Kim Uktam. If it is not replaced by Vakara, then Kimu Uktam. Kim U Uktam. Kimu Uktam. It will be same. Here you may have one doubt. In the sutra, Vaha is there. I told that Vaha is Prathama Vibhakti. How it can be Prathama Vibhakti? Because the Va is V. So, Marut Shabda, Panchami or Sashti will become Marutaha. Tu Shabda is Prathama. Tu is Prathama. And Panchami is Taha or Sashti also Taha. Like that, V also Prathama. And Vaha will become Panchami or Vaha will become Sashti also. But here, I told Vaha is Prathama. You don't find any Anubhati or how it can be Prathama. V, only V. How the sound T is Prathama and Taha is Sashti or Panchami. Like that V Prathama and Vaha will become Panchami or Sashti. So Vaha should be Panchami or Sashti. Prathama means that should be only V. समझ में आ गया कि नहीं? वा जो है वो केवल हल है. जैसे तकार केवल हल प्रथमा विभक्ति में होता है तो पंचमी में तहा होता है. मरुत मरुतः. सो त प्रथमा विभक्ति ही, तहा पंचमी या षष्ठी विभक्ति होती है. वैसे वो प्रथमा विभक्ति होना चाहिए और वहां पंचमी या षष्ठी होना चाहिए. हाँ कि नहीं? लेकिन यहाँ मैं वहां प्रथमा विभक्ति बोल के बोल रहा हूं. कैसे? तो यहाँ वो खाली वो ही है. उसके बाद जो ऐड किया गया है वो उच्चारणार्थ है. सो अकारांत है बोल के रामः की तरह वहां प्रयोग किया गया है. समझ में आ गया कि नहीं? Sir, can you repeat this? Sorry. The last one you said. Here, in example, what is coming as replacement? Is it only Vakara or Vakara plus Akara? Only Vakara. Only Vakara. So, the sutra also says that only Vakara will come as replacement. So, if Vakara should be denoted in Prathama Vibhakti, then that should be V. Right? But it is Vaha. So, V is the Prathama Vibhakti and Vaha is Panchami or Shashti of V Shabda. But here I said Vaha is Prathama Vibhakti. How come it will be Prathama Vibhakti? Means only the V is considered as the replacement letter and the added Akara is for Ucharanartha. We should not consider that Akara. So after adding that Ucharanartha Akara, it became Va Akaranta Shabda. So Prathama Vibhakti of Akaranta Shabda is like Ramaha, Vaha.
Even though that akara is used, but that is not taken into consideration. That's why the vakara is only shabda. So here vaha is prathama vibhakti. Got it? Like where we saw this kind of explanation in Samnya Prakaranam. Hakaradishu akaraha uchcharanarthaha. One more question. Here uchcharanarthaha. What does the artha shabda mean? प्राप्ति। अर्थ शब्द का अर्थ क्या है? निवृत्ति ही, निवारणम अर्थः, उच्चारण क्लेश निवृत्त्यर्थः, उच्चारण क्लेश निवारणार्थः। अर्थ शब्द का 5 अर्थ है, मैं बताया था। जी जी सब एक बार याद कीजिए, पढ़िए। So now moving to another सूत्र। नहीं सर, यहाँ जो आपने कहा कि ये वो आएगा खाली जो प्रथमा है, इसमें आकार नहीं होगा, तो इसका अर्थ क्या हुआ? नहीं, सूत्रकार का अभिमत जो वकार ही आएगा, लेकिन वहां बोल के प्रयोग किए हैं। कैसे ये प्रयोग कैसे? अच्छा, ठीक ठीक ठीक। वो आएगा मतलब वो बोल के बोलना है। वहां बोलते हैं, वहां तो षष्ठी विभक्ति में हो जाता है। जो आदेश के तौर पर आएगा, रिप्लेसमेंट आएगा, वो प्रथमा विभक्ति में निर्देश होना चाहिए। तो वो का प्रथमा विभक्ति तो वो ही है, लेकिन वो नहीं बताए, वहां बोल के बताए हैं। तो वहां को प्रथमा विभक्ति में कैसे समझे हम? वहां तो षष्ठी या पंचमी में होता है, वो शब्द का षष्ठी या पंचमी वहां होता है। तो कैसे समझे? मतलब यहाँ वो ही एक्चुअल वर्ण है, व के बाद जो आकार है वो उच्चारणार्थ है। ठीक। आकार का योजन करने के बाद वो आकारांत हो गया, इसलिए प्रथमा विभक्ति के तौर पर वाहा बोल के प्रयोग किए गए। जैसे राम शब्द का प्रथमा विभक्ति रामहा होता है, वैसे वाह शब्द का प्रथमा विभक्ति वाहा, लेकिन वहां आकार का कोई महत्व नहीं है। ठीक। खाली वकार ही लेना चाहिए। आगे इको सवर्णे शाकल्यस्य ह्रस्वश्च, ये प्रगृह्य संज्ञा विधायक सूत्र नहीं है, प्रकृति भाव विधायक सूत्र है। प्रगृह्य संज्ञा सूत्र सब खत्म हो गए, प्रकृति भाव विधायक सूत्र। इकः असवर्णे शाकल्यस्य ह्रस्वः च, 5 पद है। अनुवृत्ति के तौर पर पदांतात ये पद आता है, कहां से? एंग पदांतादति इति सूत्र से, पूर्व रूप संधि जो पढ़े हैं। उसके बाद प्रकृत्या सूत्र भी अनुवृत्ति के तौर पर आता है, और अची, ये अची शब्द भी अनुवृत्ति के तौर पर आता है। किस सूत्र से? प्लुत प्रगृह्या अचि नित्यम, उसी सूत्र से। तो ये सूत्रार्थ क्या बनता है? इकः पंचमी विभक्ति, इक इति प्रत्याहारः, इ उ र ल एते 4 वर्णाः। पंचमी विभक्ति इकः, पदान्तादपि पंचमी, अतः पदान्तात् इकः। किसी भी पद में, पद के अंत में अगर जो इक वर्ण है, इक प्रत्याहार वर्ण है, उसके बाद पदान्तात् इकः, पदान्ते यह इक वर्णः अस्ति, तस्मात् परत्र असवर्णे अचि परे। असवर्णः अच् अस्ति चेत्, इक वर्णः यः अस्ति तस्मात् भिन्नः अच् वर्णः अस्ति चेत्, नाम न सवर्णः अच् परत्र अस्ति चेत् विकल्पेन प्रकृतिभावः भवति। विकल्पेन प्रकृतिभावः भवति शाकल्यस्य मते, अतः विकल्पेन प्रकृतिभावः भवति। एवं सः इग् वर्णः यः अस्ति पूर्वत्र, तस्य विकल्प ह्रस्वः अपि भवति, ह्रस्वः भवति एवं प्रकृतिभावश्च भवति। पश्यामः, उदाहरणं पश्यामः। चक्री, अत्र चक्री नाम कः? भगवान विष्णुः। चक्रम अस्या अस्ति इति चक्री, चक्री अत्र इति पदद्वयम्। चक्री अत्र अस्ति इति एकं वाक्यं स्वीकुर्वन्तु। तर्हि चक्री अत्र, अत्र चक्री इति पदान्ते इक् वर्णः अस्ति, ईकारः।
तस्मात् परत्र अज्वर्णः अस्ति, असवर्णः अज्वर्णः अस्ति, अकारः अस्ति इति कृत्वा अत्र पूर्वत्र विद्यमानस्य इग्वर्णस्य ह्रस्वः भवति, चक्रि अत्र, एवं यथा अस्ति तथैव भवति, चक्रि अत्र इत्येव भवति। विकल्पेन यदि विकल्पः नास्ति चेत् इको यणचि इति सूत्रेण यणादेशसन्धिः भवति, चक्रि अत्र इति रूपं भवति। अवगतं वा? तर्हि पदान्ताः इति किमर्थम् उक्तं? पदान्तात् इति अनुवृत्तिः आनीतं खलु, किमर्थम् इति चेत् सः इग्वर्णः पदान्ते एव भवेत्, पदान्ते नास्ति चेत् अयं सन्धिः न भवति, प्रकृतिभावः न भवति। कथं? गौरी इति प्रातिपदिकम्, तस्य प्रथमा विभक्ति द्विवचने कथं रूपं भवति? गौरी, गौर्यौ, गौर्यः इति रूपं भवति, द्विवचने गौर्यौ इति। तर्हि अत्र गौरी इति प्रातिपदिकम्, औ इति प्रत्ययः, सुप्रत्ययः, एतद्वयं मेलनं कृत्वा गौर्यौ इति रूपं भवति, तदेव पदं भवति, गौर्यौ इति पदं। तर्हि पदस्य अन्ते कः अस्ति? औकारः अस्ति, परन्तु अत्र यत् गौरी इति अस्ति तत् पदं नास्ति, प्रातिपदिकम् अस्ति। गौरी औ, इदं गौरी यत् शब्दस्वरूपमस्ति तत् पदं नास्ति, औ प्रत्ययस्य योजनेनैव पदं भवति, परन्तु पद इति संज्ञा प्राप्ति पूर्वं यत् रूपमस्ति तत् प्रातिपदिकम् इति उच्यते, मूल शब्दस्वरूपम्। अतः गौरी इति अन्ते ईकारः इग्वर्णः अस्ति चेदपि पदान्ते नास्ति, पदं नास्ति तत्, अतः तत्र प्रकृतिभावः न भवति। गौरी औ, परत्र अच् अस्ति चेदपि तत्र सन्धिः भवति, गौर्यौ इति रूपं भवति, अतः पदान्ते इत्येव स्वीकर्तव्यम्। पदान्तात् इक्वर्णात् परत्र, यदि असवर्णः अच् प्रत्ययः, अच् वर्णः अस्ति चेत् तदानीं पूर्वत्र इक्वर्णस्य ह्रस्वः भवति, एवं प्रकृतिभावोऽपि भवति, सन्धिः न भवति विकल्पेन। एवं अयं च विधिः, प्रकृतिभावः विधिः, यः ह्रस्वः भवति एवं प्रकृतिभावश्च भवति, सः समासे न भवति, पृथक् पृथक् पदे एव भवति। चक्री अत्र, अत्र समासः नास्ति, वाक्यं चक्री अत्र अस्ति, समासे तु न भवति। किमर्थम्? उदाहरणं पश्यन्तु, तदेव वार्तिकं, न समासे इति वार्तिकं, समासे अयं प्रकृतिभावः न भवति इति। पश्यामः, वाप्याम् अश्वः इति सप्तमी तत्पुरुष समासः, वापी इति स्त्रीलिङ्गशब्दः, तस्य सप्तमी एकवचनं वाप्याम् इति भवति। वापी नाम कः? वापी इति कूपः, यत्र अन्ते अन्तः गन्तुं सोपानानि भवन्ति, बृहत् बृहत् कूपः भवति, दशकूपसमावापी इति उच्यते। दशकूपाः यत्र एकत्र भवन्ति चेत् तादृक् बृहत् कूपः अस्ति चेत् तत् वापी इति उच्यते। कुआं मतलब नॉर्मल हम जानते हैं, जहाँ से हम पानी निकालते हैं, लेकिन इतने बड़े बड़े कुआं होते थे गांव में, जहाँ अंदर जाने के लिए सीढ़ियां होती थी, उसी टाइप के कुआं को वापी बोलते हैं। दशकूप समावापी, दशवापी समो ह्रदः, ऐसे कोई श्लोक कहीं पढ़े थे। 10 कुआं का समान एक वापी होता है, और 10 वापी के समान एक ह्रद होता है। ऐसे ह्रदः मतलब लेक, ठीक है। तो वाप्याम अश्वः, जो अश्व वापी में है मतलब गिर गया है, वाप्याम अश्वः, इसको समास करने से वाप्यश्वः, वापी अश्व हो जाएगा। ये समास है, क्योंकि ये समास है इसीलिए यहाँ ये वापी एक पद था, वाप्याम, वो सप्तमी विभक्ति का लोप करने के बाद भी ये वापी पद ही है, पदांत में होने से भी यहाँ संधि नहीं होगा, प्रकृति भाव नहीं होगा, संधि हो जाएगा वाप्याम अश्वः, यणादेश संधि हो जाएगा वाप्याम अश्वः, वाप्यश्वः। अगर प्रकृति भाव होता तो वापी अश्वः ऐसे ही होना है, ह्रस्व होके वो प्रकृति भाव वैसे ही रहना है, लेकिन वहां वैसे नहीं होगा, वाप्यश्वः।
Here another sutram which tells about Prakriti Bhavaha. Optional Prakriti Bhavaha. The sutra is Iko Savarne Shakalyasya Hrasvascha Padachhedaha Ikaha Asavarne Shakalyasya Hrasvaha Cha. 5 words are there. Anuvrittihi. Padantat. The word Padantat comes from Eng of Padantadati Sutram, and the Sutram Prakritya Sutram also comes as Anuvrittihi, and another word Achi from the Sutram Yuta Pragrihya Achinityam. So the Sutra Artha is Ikaha is Panchami Vibhaktihi, Ikaha is Pratyaharaha, I, U, R, L, 4 letters denoted by this Pratyahara. Ikaha also Panchami Vibhakti. Padantat Ikaha, the ik letters which are at the end of any word, and after that kind of ik letters, if any Asavarana Ach, different Ach, which is not similar to previous ik letter, different Ach letter is following that word ending ik letter, then both will be remain as it is, and the ik letter, if it is dirgha, then it will become hasva and no sandhi will happen, and it is optional. Padantadikaha asavarane achipare va prakritya bhavati evam ikaha hrasvascha bhavati. Ikaha hrasvaha bhavati evam sandhi na bhavati ityartha. The ik letter will become hrasva and there won't be any sandhi. And the udaharanam is chakri atra. Chakri means one who has chakram. Chakram means wheel. So one who has wheel always in its hand. The chakri word refers to Lord Vishnu. So chakri atra. Here chakri is a padam and it's ending with ikara, which is a ik pratyahara letter. And that ik pratyahara letter is followed by a different kind of aj letter, that is akara. In this situation, the ikara, the ik varna ikara will become hrasva. So chakri and atra, both these words will remain as it is. Chakri atra. Though this vidhi is optional, if it won't come, then iko yanachi, yanadesha will happen. So the form will be chakriyatra. Yakara will come as replacement in the place of ikara. Chakriyatra. And there is a question, why padanta? Only if ik letter is followed by a savarna ach, then this the ik will become hrasva and there won't be sandhi. Like this we can understand why padanta, why we should consider the ik letter should be a padanta. If we won't consider that padanta, then gauri au, the gauri shabda, prathama vibhakti dvivachanam form is gauriyau. Here the gauriyau is the padam. Before that gauriyau, the previous step is gauri is pratipadikam or the root word, and the au is the suffix or pratyaya. When we add these two, combine these two, then the form padam will come gauriyau. So here padam is gauriyau and the padanta varna is aukara. But gauri is not padam, hence the ikara also not considered as padanta ik. Here padanta ik is not there, that's why the sandhi is happening, the rupam we get gauriyau. Otherwise here also gauri au, the prakriti optional rupam also will be there. Though we consider as padanta, so here gauri is not padantam, that's why normal sandhi will happen. And this prakriti bhava, optional prakriti bhava, will only happen when there is no samasa in between those two words. Those two words are not in samasa. If these kinds of words are in samasa, then this sandhi, this prakriti bhava won't happen. Vapyam ashvaha. Vapi is a river, which has an arrangement of steps to go inside the Vapi. It is also a well, a big well, where there will be steps
to go inside. That kind of well is called vapi. This is ikaranta shabda, ikaranta strilinga shabda. So saptami vibhakti of vapi is vapyam. Vapyam ashwaha. The horse which is in that vapi is called vapyam ashwaha. And if we do saptami samasa, saptami tatpurusha samasa, then both these words are vapyam ashwa, vapi ashwaha. Here, even though that vapi is considered as padantam ik, but hence it is in samasa, this prakriti bhava won't happen. Normally, yanadesha sandhi will happen. Vapyashvaha. Got it? Now, another sutram. This is not related to any prakriti bhava sandhi, but hence the gauryav rupam has come here. Related to that gauryav rupam, one sutram is there that we will see. Do you remember Anachi sutram? Anachicha. What does that sutram say? Dvitvam. Achaf parasya yaraha dve vastaha natu achi. And what kind of samasa? Na ach anach. Nai tatpurusha samasa. And how the nai is relating with the shabda. Two kinds of anvaya is there. Paryudasaha prasajya pratishedhaha. Okay. Achorahabhyam dve achaha rahabhyam dve iti त्रीणि पदानि सन्ति. अचः इति पंचमी विभक्ति. नाम अज्वर्णात् परत्र. रहाभ्याम् इति पंचमी विभक्तिः द्विवचनं. तत्र आदौ समासः. ऋच हृश्च रहौ रश्च हृश्च हृच रहौ. पुनः वदामि. रश्च हश्च रहौ. रश्च यथा रामश्च कृष्णश्च रामकृष्णौ इति भवति तद्वत् रश्च हश्च रहौ नाम रेफः हकारः. पंचमी भक्तिं स्वीकुर्मश्चेत् रहाभ्याम् इति भवति. रामाभ्याम् रामकृष्णाभ्याम् इति यथा तद्वत् रहाभ्याम्. रहाभ्याम् नाम रेफ हकाराभ्याम् इत्यर्थः. नाम आदौ अज्वर्णः तदनन्तरं रेफः नो चेत् हकारः अस्ति चेत् तस्मात् परत्र यदि यर् वर्णः अस्ति चेत् यरः एवं वा इति पदद्वयम् अनुवृत्तिरूपेण आगच्छतः. कस्मात् यरो नुनासिके नुनासिको वा इति सूत्रात् यरः वा इति पदद्वयम् अनुवृत्तिरूपेण आगच्छति. तर्हि सूत्रार्थः कः भवति? अचः नाम अचः परत्र रेफः नो चेत् हकारः अस्ति चेत् तस्मात् परत्र यदि यर् वर्णः, यर् नाम प्रत्याहारः, हय वरट् इत्यत्र य आरभ्य सशसर् पर्यन्तं रेफ पर्यन्तं ये वर्णाः सन्ति ते वर्णाः यदि भवन्ति चेत् तेषां द्वित्वं भवति. विकल्पेन विकल्पेन द्वित्वं भवति. नाम सः यर् वर्णः द्विः प्रयोगः भवति तस्य. नाम द्वयं द्विवारं तस्य प्रयोगः भवति. द्विवारं तस्य यर् वर्णस्य प्रयोगः भवति. कदा? आदौ अज्वर्णः तदनन्तरं रेफः तदनन्तरं यर् वर्णः. नो चेत् आदौ अज्वर्णः तदनन्तरं हकारः तदनन्तरं यर् वर्णः अस्ति चेत् यर् वर्णस्य द्विः प्रयोगः भवति विकल्पेन. उदाहरणं पश्यामः. सूत्रार्थः कः? अचः पराभ्यां रेफ हकाराभ्यां परस्य यरः द्वित्वं विकल्पेन भवति. उदाहरणं पश्यन्तु. गौर्यौ इति रूपं. तत्र कथमस्ति? गौर्यौ इति विभागं कुर्मश्चेत् ग औ ऋ य औ वस्तुतः. परन्तु अत्र औ इति अज्वर्णः. अज्वर्णात् परत्र रेफः इत्युक्ते ऋ इति अस्ति. तदनन्तरं यर् वर्णः इत्युक्ते यकारः अस्ति. तस्य विकल्पेन द्वित्वं भवति. नाम य य इति आगच्छति अनेन सूत्रेण. अचोरहाभ्यां द्वे इति विकल्पेन द्वित्वं भवति चेत्
गौर्यौ इति रूपं भवति। तद् यकारद्वित्वं नास्ति चेत् केवलं गौर्यौ इत्येव भवति। अत्र महान् विशेषः कोऽपि नास्ति। एवम् अस्ति चेदपि तत् साधुरेव। इफ् those yakaras, two yakaras are there, then also we should consider as it is sadhu. Okay. Achorabhyam dve. This sutra is not related to any sandhi sutram, but earlier Anachi sutram we learnt. Anachicha. The Anachicha also is not any sandhi sutram, but related to Yanadesha sandhi. There should be, the yakara should be pronounced twice. That's why that sutra came. Like that here also this sutra tells about the yar varana should be pronounced twice. And what are the conditions? Achorahabhyam dve. Three words are there. Achaha, rahabhyam, dve. And two words, yaraha and va. These two words come as anuvritti from the sutra. Yaro nunasike nunasiko va. So achaha is panchami vibhakti. So after a letter, if rahabhyam, if repha or hakara is there, repha or hakara, rascha, hascha, rahau in prathama vibhakti, and in panchami vibhakti it will become rahabhyam. That is also panchami. So after any aj letter, if repha is also there or hakara is also there, and after this repha or hakara, if yar varna is there, yar is the pratyahara, yar pratyahara, starting from hayavarat yakara and ends with seshasar sutram rakara, repha. So if these pratyahara letters are there, then these letters should be pronounced twice, optionally. Achaf parasya, repha hakarat parasya, nama repha hakarabhyam parasya yaraha, dvitvam vikalpena bhavati. So in the example, gauryo, in the word gauryo, the letters are like this: g, au, ir, yu, au. So in this sequence, if we consider the au, the first, if we consider that au as ajvarna, and after that ajvarna the repha is there, and after that repha the yakara, which is yar pratyahara letter, that yakara will be doubled or pronounced twice optionally. So if it is doubled optionally, then the form will be gauriyau. Though it is optional, without doubling yakara, the normal form will be gauriyau. And now comes the last sutram of Prakriti Bhavaha in this text. Rityakaha, Riti Akaha iti padadvayam. Riti iti saptami vibhakti. R iti shabdasya taparakaranam kurmaschet rit iti prathama vibhakti. Tasya saptami vibhakti riti nama riti pare hrasva rikare pare iti artha. R iti shabdena savarnanapi grahitum shaknumaha hrasvavarnaha. इति लिकारो यतहि ऋलु वर्णयोर्मिथ सावर्ण्यं वाच्यम् इति वार्तिकम् अस्ति. अतः ह्रस्व ऋकारे परे इति चेत् ह्रस्व ऋकारे ह्रस्व लिकारे च परे इत्यर्थः. ऋति नाम ह्रस्व ऋकारे परे उत ह्रस्व लिकारे परे इति. अकः इति पंचमी विभक्तिः. पूर्वसूत्रं यदस्ति तत्सर्वं शाकल्यस्य ह्रस्वश्च इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रात् शाकल्यस्य ह्रस्वश्च इति पदद्वयम् अनुवर्तते. प्रकृत्या इति सूत्रम् अनुवर्तते. एवं एङ्गः पदान्ताद् अति इति सूत्रात् पदान्ताद् इति अनुवर्तते. तर्हि सूत्रस्य अर्थः कः? पदान्तात् अकः. पूर्वं पदान्तात् इकः इति आसीत्, अधुना अकः. यदि पदान्ते अक् प्रत्याहार वर्णाः सन्ति तस्मात् परत्र यदि ह्रस्व ऋकारः नो चेत् ह्रस्व लिकारः अस्ति चेत् तर्हि पूर्व अग्वर्णस्य ह्रस्वः भवति एवं प्रकृतिभावश्च भवति विकल्पेन पूर्वदेव.
उदाहरणं पश्यामः। सप्त ऋषयः इति। सप्त इत्यत्र अग्वर्णः अस्ति, परत्र ह्रस्वऋकारः अस्ति इति कृत्वा विकल्पेन प्रकृतिभावः भवति, ह्रस्वोऽपि भवति। अत्र विद्यमानः अग्वर्णः ह्रस्व एव, अतः सप्त ऋषयः इति भवति। तद् नास्ति चेत् गुणसन्धिः भवति, अर् इति आदेशः भवति। सप्तर्षयः, ब्रह्मा ऋषिः, ब्रह्मा अक्वर्णः अस्ति, ऋषिः इति ह्रस्वऋकारः अस्ति। तर्हि तत् ह्रस्वः भवति, पूर्वत्र विद्यमानस्य अग्वर्णस्य ह्रस्वः भवति, एवं प्रकृतिभावः भवति चेत् ब्रह्मा इति दीर्घस्य स्थाने ब्रह्म इति भवति, एवं ऋषिः ब्रह्म ऋषिः इति भवति। विकल्पेन भवति इति अयं प्रकृतिभावः इति उक्तत्वात् गुणसन्धिः अपि भवति, अर् इति आदेशः भवति, ब्रह्म ऋषिः इति, अर् इति आदेशः। अवगतं वा? So this is the last Prakriti-bhava sutram in this text. Rityakaha, Riti, Akaha, there are two words. Riti means Saptami Vibhakti of Hrasva Rikaraha. Rit is Taparakaranam. So Prathama Vibhakti is Rit and Saptami Vibhakti will be Riti. Hence, Rilivarnayor Mithassavaranyam Vachyam. This Vartika says that R and L both should be considered as Savarnam. So Riti means Hrasva Rikara and Hrasva Likara also we should consider. So if Hrasva Rikara and or Hrasva Likara are following what? Akaha, Akaha, Ag letters, or even Rilik Pratyahara, Ak Pratyahara letters, and the Padantad also comes from Eng of Padantadati as Anuvrittihi. So Padantad Akaha, if these Ak letters are at the ending of any Padam, and these Ak letters are followed by Hrasva Rikara or Hrasva Likaraha, then as per Shakalyasya Matam, as per Shakalya Maharshi's opinion, the Ak letter will become Hrasva and remain as it is, or Prakriti Bhava will happen. And though this is in the in Shakalya Maharshi's opinion, this vidhi will be considered as optional. And when it is optional, optionally it will become Hrasva and Prakriti Bhavaha. Other than that, the Sandhi Rupam also will be there. When we don't do optional this Prakriti Bhavaha, Sandhi Rupam will also be there. Let's see some examples. Sapta Rishayaha. There are two words, Sapta Rishayaha. So Sapta, the word ending Akara is Ak Pratyahara letter, and it is followed by Hrasva Rikara. So if the Prakriti Bhava happens, if it is Dirgha Ag letter, then it will become Hrasva. But here is Hrasva is there. So Sapta Rishayaha without any Sandhi, that will be same. That will remain same. Though it is optional, the Sandhi Rupam also will be there. Saptarshayaha Guna Sandhihi. A and R will be replaced by the phrase Ar. Saptarshayaha. Another example. Brahma Rishihi. Brahma is the Chaturmukha Brahma. Brahma Rishihi. So here, Rityakaha, as per this sutra, Rityakaha, the Ag letter, Akara, is at the end of the word Brahma, and Padantam, this is Padantam. So that Akara, Ag letter is followed by Ag letter is followed by Hrasva Rikaraha Rishihi. So the Ag letter will become Hrasva and remain as it is. So Brahma Rishihi, by using Rityakaha Sutram. If it is optional, then the Sandhi form also will be there. The Akara and Rikara, both these letters will be replaced by the form, the phrase Ar, because it is Guna Sandhi. So Ar will be replacing the Akara and Rikara. So the Sandhi form will be Brahmarshihi. So this is the At Sandhi, totally At Sandhi Prakarana. From next class,
we will start Hal Sandhi. The Sandhi among Vyanjana letters or consonants. Sorry for taking too much time today. I wanted to finish this Atsandhi, Prakriti Bhava today itself, that's why. So from next week, we'll start Hal Sandhi.